श्रीवेङ्कटेशभुजङ्गम् मुखे चारुहासं करे शङ्खचक्रं गले रत्नमालां स्वयं मेघवर्णं तदा दिव्यशस्त्रं प्रियं पीतवस्त्रं धरन्तं मुरारिं भजे वेङ्कटेशम् सदा भीतिहस्तं मुदा जानुपाणिं लसन्मेखलं रत्नशोभाप्रकाशं जगत्पादपद्मं महत्पद्मनाभं धरन्तं मुरारिं भजे वेङ्कटेशम् अहो निर्मलं नित्यमाकाशरूपं जगत्कारणं सर्ववेदान्तवेद्यं विभुं तापसं सच्चिदानन्दरूपं धरन्तं मुरारिं भजे वेङ्कटेशम् श्रियाविष्टितं वामप्रक्षप्रकाशं सुरैर्वन्दितं ब्रह्मरुद्रस्तुतं तं शिवं शङ्करं स्वस्ति निर्वाणरूपं धरन्तं मुरारिं भजे वेङ्कटेशम् महायोगसाध्यं परिभ्राजमानं चिरं विश्वरूपं सुरेशं महेशम् अहो शान्तरूपं सदा ध्यानगम्यं धरन्तं मुरारिं भजे वेङ्कटेशम् अहो मत्स्यरूपं तदा कूर्मरूपं महाक्रोडरूपं तदा नारसिंहं भजे कुब्जरूपं विभुं जामजग्नं धरन्तं मुरारिं भजे वेङ्कटेशम् अहो भद्ररूपं तदा कल्किरूपं प्रभुं शाश्वतं लोकरक्षामहन्तं पृथक्काललब्धात्मलीलावतारं धरन्तं मुरारिं भजे वेङ्कटेशम्